व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। ओम शांति शांति शांति। धन्यवादः। धन्यवादः। उमापति महोदयाः इदानीम् अद्यतनः विषयः वर्तते श्रीमद्भागवतम् इति। पुराणेषु 18 पुराणेषु प्रख्यातं विशिष्टं पुराणं वर्तते श्रीमद्भागवतं। श्रीकृष्णलीलावर्णनात्मकम् एवमेव भागवतोत्तमानां चरितोपनिबद्धं पुराणं श्रीमद्भागवतपुराणं। तो हि श्रीमद्भागवते ज्ञानभक्त्योः स्थानं, यतोहि 9 भक्तयः उक्ताः सन्ति। एवमेव विषयः अपि वर्णितः अस्ति। एवमेव अवताराणां श्रीमन्नारायणस्य 24 आहत्य 10 एवं 24 अवताराणाम् उल्लेखः इत्यादि विषयाः वर्णिताः सन्ति श्रीमद्भागवते। एवं अतः श्रीमद्भागवते ज्ञानभक्त्योः स्थानं कथं वर्तते इति तत्र सप्रमाणं सोपपत्तिकम् उद्बोधयितुम् अत्र अस्माकम् आह्वानम् अङ्गीकृत्य समुपस्थिताः श्रीमन्तः डॉक्टर एस् उमापति महोदयाः। एते महाशयाः तत्रैव मद्रास संस्कृत इदानीं तु सहायक आचार्यरूपेण साहित्य विभागे कार्यं कुर्वन्तः सन्ति। श्री मद्रास संस्कृत कलाशालायां मद्रपुरीस्थ संस्कृत कलाशालायां सहायक आचार्यरूपेण कार्यं कुर्वन्तः सन्ति। एवं एतेषां महोदयानां भाग्यं वर्तते तत्रैव मद्रास संस्कृत कलाशालायाम् अधीत्य तत्रैव अध्यापकरूपेण कार्यं कुर्वन्तः सन्ति। एते महाशयाः MA संस्कृतं वेदान्ते आचार्याम् एवं MPhil DAD BEd PhD इत्यादि उपाधिं प्राप्तवन्तः। एवं साहित्य अध्यापकरूपेण बहुकालात् अध्यावधि कार्यं कुर्वन्तः सन्ति अध्यापकरूपेण। एवं सांप्रदायिकरीत्या शुक्लयजुर्वेदस्य अध्ययनमपि कृतवन्तः एते महाशयाः। एवं कृष्णप्रेमस्वामिभिः एते पुराणाचार्यः इति पुरस्कारेण सभाजितः वर्तन्ते। एवं विपश्चिन्मणिः इति अन्यः पुरस्कारः अपि एतेषां महाशयानां वर्तते। एवं श्रीमद्भागवत प्रसारे च एते महाशयाः इदानीं नाम भागवत प्रचारमपि कुर्वन्तः सन्ति। एतेषां महाशयानां व्याख्यानम् अद्य वयं श्रोतुं सन्नद्धाः स्मः। तदनन्तरं पुनः एकवारम् अहं स्वागतं व्याहरामि। व्याख्यानात् पूर्वम् अध्यक्षभाषणं कर्तुम् आचार्य के नीलकण्ठ महोदयान् सविनयं प्रार्थये। धन्यवादाः संतोष शर्मन्। उमापति महोदय नमो नमः, स्वागतम्। हरिः ओम् श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ तच्छंयोरावृणीमहे गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजं शन्नो अस्तद्विपदे शञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ईशानः सर्वविद्यानां भूतानामीश्वरः परः
पुनातु सर्वदा चास्मान् शब्दब्रह्ममयः शिवः। महान् सन्तोषः। अद्य भागवते श्रीमद्भागवतमहापुराणे ज्ञानभक्त्योः स्थानम् इति अंशम् उद्दिश्य व्याख्यातुम् अस्माकम् अकादम्याः आह्वानम् अङ्गीकृत्य आन्लैन् माध्यमेन अत्र सम्प्राप्ताः उमापतिवर्याः। उमापतिवर्याणां परिचयस्तु कृतः इदानीम् अस्माकं सन्तोषेण। तेन अस्माभिः ज्ञातुं शक्यते महानुभावानाम् एतेषां वैशिष्ट्यम्। किं वा वदामः, भागवतं तु अत्युत्तमं परमं ज्योतिः अस्ति। भागवतम् इयं ज्योतिः विद्योतयति विद्योतयति सचेतसां चेतांसि। न केवलं विद्योतयति ज्योतिः सचेतसां चेतांसि, अपहरति मालिन्यं मलिनात्मकानां, जागरयति सर्वथा चेतस्सु अध्यात्मतत्त्वं, प्रबोधयति विवेकं। वयं सर्वे जानीमः। इदानीं सन्तोषेण अपि उक्तं, समस्त पुराणसाहित्ये न तादृशं पावनम् अत्यन्तं मधुरं चेतः प्रसादजनकं वर्तते यथा श्रीमद्भागवतपुराणम्। अन्यत् पुराणं वर्तते। भागवतम् अध्यात्मरतिं जनयति, ब्रह्मनिष्ठां कल्पयति, भगवद्भक्तिं सृजति अस्मासु, सदाचारसरणिं बोधयति। एवं विद्यावतां भागवते परीक्षा इति तु लोकोक्तिः वयं जानीमः एव। परमनिष्ठागरिष्ठः भागवतोत्तमः उमापतिवर्यः इदानीं श्रीमद्भागवतपुराणे ज्ञानभक्त्योः वैशिष्ट्यम् उद्दिश्य अस्मान् उद्बोधयिष्यन्ति। अद्यतनव्याख्यानं सरल संस्कृतभाषया एव भवति। वयं जानीमः, कदाचित् संपूर्णतया संस्कृतभाषया एव भवति चेत् कदाचित् केचन सम्यक्तया अवगन्तुं न पारयन्ति इति। तथा नास्ति। सम्यक्तया अवगन्तुं पारयन्ति। श्रवणं कर्तव्यं भाषायाः ज्ञानाय, भाषायाः तत्त्वं ज्ञातुं, भाषायाम् आधिपत्यं प्राप्तुम् अस्माभिः अवश्यं भाषा श्रोतव्या भवति। तस्मात् कारणात् मध्ये मध्ये अस्माभिः संस्कृतभाषया एव व्याख्यानानि संरचितानि वर्तन्ते। तेषु व्याख्यानेषु अद्यतनं व्याख्यानं संस्कृतभाषया भवति। अन्त्ये यथा कथमपि अस्माकं सन्तोषः वा वरलक्ष्मी वा अहं वा तेलुगुभाषया किञ्चित् निमेषद्वये निमेषत्रये तस्य सारांशं तु वदिष्यामः एव। अन्यथा भवद्भिः न चिन्तनीयमिति सम्प्रार्थ्य इदानीं पुनः एकवारम् अस्माकं सर्वेषां पक्षतः उमापतिवर्यान्, एते साहित्यविभागे प्राध्यापकाः, कृतभूरिपरिश्रमाः, तान् पुनः एकवारम् अस्माकं सर्वेषां पक्षतः आह्वयामि अस्मान् स्वव्याख्यानेन पावयितुम्। उमापतिवर्याः आगच्छन्तु, भागवतमाधुर्यं श्रावयन्तु। नमो नमः। उमापतिवर्याः। श्रीगुरुभ्यो नमः।
कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं। भूतेर्महद्भिर्यैमाः पुरो विभुः निर्माय शेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृष्टिष्ट भगवान् वचांसि मे। श्रीगुरुभ्यो नमः। प्रथमम् एतादृशकार्यक्रमस्य आयोजकेभ्यः तत्रापि प्रति कार्यक्रमं विशेषतया तत्र स्थित्वा आह्वानं कृत्वा विशेष परिश्रमं कुर्वद्भ्यः संस्कृत अकाडेम्याः निर्देशकवर्येभ्यः एवं अन्येभ्यः समायोजकेभ्यश्च मम कृतज्ञतां प्रणतिं च निवेद्य, यद्यपि आचार्यैः इदानीम् उक्तं संस्कृतभाषायाः वर्धनं भवतु इति कृत्वा संस्कृतभाषयापि कार्यक्रमः आयोज्यते, तत् सत्यमेव। यथा अस्माभिः उच्यते स्पर्धया वर्धते विद्या इति, तद्वत् वादेन अथवा श्रवणेन भाषावृद्धिः भवत्येव। अतः इदमपि सत्यमेव। परन्तु मत्पक्षतः मम हीनता वर्तते तेलुगुभाषायाः नाम अविद्यात्वं मम अस्ति। वेदान्तिभिः इदमपि स्वीक्रियते, अविद्या इति अस्माभिः नास्ति इति ज्ञायते खलु। इदम् अस्मिन् विषये मम ज्ञानं नास्ति इति किञ्चित् ज्ञानम् अस्माकम् अस्ति। तद्वत् अस्याः भाषायाः मधुरवाण्याः तेलुगुभाषायाः ज्ञानं नास्ति इति किञ्चित् न्यूनतामपि ते समर्थितवन्तः। सत्यमेव। नैव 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 तथा चिन्तनीयं। भवतु। वयं सर्वे संस्कृतं श्रोतुम् इच्छामः। एवम् एवम् एवम्। अतः तत्र दोषो नास्ति पुस्तकस्य, परन्तु महान्तः दोषानपि गुणत्वेन स्वीकुर्वन्ति इत्येव। अतः इदम् असत्यमिति न वदामि, सत्यमेव। अस्तु, विषये इदानीं प्रविशामः। श्रीमद्भागवतपुराणे अनेके विषयाः भवन्ति वक्तव्याः। यथा अयं कार्यक्रमः सन्तोषेण सन्तोषमहोदयैः आरब्धः, तैश्च ससन्तोषं तत्र विषयाः तैरेव प्रतिपादितः। अत्र ज्ञानविषये, भक्तिविषये एवं भगवतः अनेके अवताराः, प्रथमस्कन्धे 24 अवताराः भगवता वर्ण्यते। एवमेव अन्यत्र तत्र यदि पश्यामः तर्हि अनेके अवताराः सन्ति। एवमेत अतिरिच्य हंसावतारः इत्यादिकं तत्र एवम् अनेके पृथु अवतारः इत्यादिकम् अस्माभिः अवतारत्वेन परिगण्यन्ते। एवं भवन्ति अनेके अवताराः, तेपि अत्र विषयाः भवितुमर्हन्ति। एवं भागवतरीत्या यदि पश्यामः, साक्षात् भगवतः कृष्णस्य चरित्रम् अत्र प्रधानं भवति इति। एवम् उपदेशात्मकं, यथा महाभारते तादृशविस्तृते महाभारते 18 अध्यायाः प्रसिद्धिं गताः, तद्वत् उपदेशरूपाः भवन्ति भगवद्गीता इति। तद्वदेव अत्रापि उद्धवगीता इति 11 स्कन्धे विद्यमानः भागः तथा भगवता एव साक्षात् उपदिश्यते इति तस्य वैशिष्ट्यमपि वक्तुं शक्यते। एवम् अनेके विषयाः भवन्ति, परन्तु चरित्ररूपेण अस्माभिः बहुधा पुराणं तु श्रूयते एव। नाम चारित्रिकरीत्या ध्रुवचरित्रं, प्रह्लादचरित्रम्, अम्बरीषचरित्रम् इति प्रायशः पौराणिकीकथारूपेण सप्ताहपारायणकाले वा अथवा अन्यस्मिन् सन्दर्भे वा कथाः श्रूयन्ते, चरित्राणि उच्यन्ते एव बहुभिः। अतः अत्र अस्मिन् कार्यक्रमे किञ्चित् तात्विकविषयः भवतु इति मनसि कृत्वा एव भक्तिज्ञानयोः स्थानं, भागवते भक्तिज्ञानयोः स्थानं किम् इति। पुस्तकत्या इदं तु सर्वैः ज्ञातमेव, परन्तु आचार्यैः इदानीं नीलकण्ठमहोदयैः तथा उक्तं, तत्र किञ्चित् सप्रमाणं सयुक्तिकं विचारः क्रियते तावदेव। अतः अज्ञातस्य विषयस्य किञ्चित् कथनम् इति न, सर्वैः ज्ञातः अयं विषयः, परन्तु किञ्चित् प्रमाणेन अस्माभिः अत्र प्रस्तूयते। वस्तुगत्या
अस्माकं सर्वेषां लक्ष्यं वर्तते मोक्षरूपः परमपुरुषार्थः इति। नाम अतः एव पुरुषार्थचतुष्टये धर्म अर्थ काम मोक्ष इति तुरीयं तत्त्वमस्ति मोक्षः। तस्य प्राप्त्यर्थम् उपायाः चिन्त्यन्ते, तर्हि साधनानि भवन्ति कानिचन। तत्र मोक्षस्य साक्षात् कारणं भवति ज्ञानं, ज्ञानादेव तु कैवल्यम् इति सिद्धान्तः अद्वैतवादिभिः उच्यते। एवं भक्तिसम्प्रदायः इति तत्र ये सन्ति तेषां वादः भवति भक्त्या एव मोक्षः भवेत्। तेन च मोक्षे किञ्चित् वैशिष्ट्यमस्ति। भक्तिसाधनत्वेन साधितः अयं मोक्षः, अथवा ज्ञानसाधनत्वेन ज्ञानसाधनीभूतमोक्षः इति किञ्चित् वैशिष्ट्यं वक्तुं शक्यते। अत्र उभयोः प्रमाणमस्ति इदं भागवतं पुराणम्। अस्य भागवतपुराणस्य अनेकं वैशिष्ट्यम् अस्ति। साक्षात् भगवता एव व्यासेन उच्यते, श्रीमद्भागवतपुराणे एव बहु सर्वाणि कार्याणि कृत्वा सर्वविधग्रन्थान् विरचय्य अन्ते मनश्शान्तिम् अप्राप्ताः व्यासमहर्षयः भगवतः मुनेः नारदस्य वचनात् इदं ग्रन्थं नाम इदं पुराणरत्नं रचितवन्तः इति। तथा च सर्वेषामपि पुराणानाम् एवं महाभारतस्य रचनानन्तरं विरचितम् इदं पुराणं श्रीमद्भागवतपुराणम् इति ज्ञायते। इदं कुतः उच्यते इत्युक्ते अनेकेषां ग्रन्थानां रचनानन्तरं यत् क्रियते तत्तु पूर्वतनग्रन्थानां सारभूतं भवेत्। अतः एव विज्ञान अथवा भाषाविज्ञानिभिः कालिदासस्य विषये महान् गम्भीरः विचारः क्रियते। कालिदासः कदा आसीत्, कालिदासस्य ग्रन्थाः के आसन्, तेषां ग्रन्थानां पौर्वापर्यम् इत्यादिकमपि तैः परीक्ष्यन्ते। तत्र कारणं तैः उच्यते एवं, शाकुन्तलं तावत् तस्य अन्तिमं नाटकं स्यात्, दृश्यकाव्यं स्यात् इति। तत्र कारणं तैः उच्यते, इतरयोः ग्रन्थयोः नाम दृश्यकाव्ययोः मध्ये यत् सौष्ठवमस्ति तदपेक्षया अत्र आधिक्यमस्ति। अतः शाकुन्तलम् अन्ते कृतं स्यात्। अतः यस्य कालः अपि न ज्ञातः तस्य कृतिविषये तु कश्चन निर्णयः क्रियते भाषाविज्ञानिभिः। तत्र कारणम् इदमेव उच्यते, तथा सौष्ठवं भवति। यतः कृत्वा कृत्वा अभ्यासो जायते, तर्हि अन्ते क्रियमाणं बहु सुन्दरं स्यात्। अतः तत् अमूल्यं भवेत् इति कृत्वा अत्रापि भगवता व्यासेन इदं भागवतपुराणम् अन्ते कृतम् इति ज्ञायते। तेन च सर्वपुराण इतिहास सारभूतम् इदं पुराणं भागवतपुराणम् इति। भगवान् इति उच्यते चेत् साक्षात् कृष्ण एव इति तु अस्माभिः व्यवहारेणैव ज्ञायते। भगवत्शब्दवाच्यः भवति साक्षात् कृष्ण एव। अतः इतरेषां गीतानां विषये तु सूतगीता, रुद्रगीता एवं किञ्चित् गीताशब्दस्य जायन्तेय गीता एवं व्यवहारः क्रियते। परन्तु भगवता यदुक्तं कृष्णेन तस्य भगवद्गीता एवमेव भागवतम् इति उच्यते। तर्हि भागवतं नाम भगवान् कृष्णः, तत्तु भागवते एव उच्यते। कृष्णस्तु भगवान् स्वयम् इति भागवते एव कृष्णः एव परिपूर्णस्वरूपः भगवान्। तर्हि अन्ये तु अवताराः अंशभूताः इति स्वीक्रियते। तादृशस्य भगवतः कृष्णस्य अत्र वैशिष्ट्यमस्ति। तच्चरित्रकथनार्थमेव इदं पुराणम्। एवं भगवतः एव विषये भगवतः एव यानि स्तोत्राणि गुणवर्णनात्मकानि स्तोत्राणि तेषां कथनार्थं तेषां प्रकाशनार्थम् इदं भागवतं पुराणम् आगतम् इति ज्ञायते। अतः अनेकेषां धर्माणां कथनानन्तरम् अर्थात् महाभारतरचनानन्तरम् अयं ग्रन्थः इदं पुराणरत्नं विरचितं भगवता इति ज्ञायते। इदं तु भागवतस्य वैशिष्ट्यम्। अस्तु, इदानीं भागवते भक्तिज्ञानयोः स्थानं, भक्तिज्ञानयोः
इति कथनेन साधनभूतानां त्रयाणां मध्ये, यतः मोक्षः तावत् अस्माकं परमं लक्ष्यं, तस्य साधनभूतानां कर्म भक्ति ज्ञानानां मध्ये भक्तिज्ञानयोः अत्र स्थानं स्वीकृतमस्ति। यतः उभयोः अपि विषये कर्मणः किञ्चित् न्यूनत्वम् अस्ति, नाम श्रेष्ठत्वं नास्ति इति ज्ञायते। अर्थात् कर्मणा एव ज्ञानमपि भवेत्, कर्मयोगेनैव ज्ञानसिद्धिः एवं कर्मयोगेनैव भक्तिः इति उभयत्रापि कर्मयोगस्य साधनत्वं वर्तते। तत्तु वेदान्तभिः तत्र कर्मयोगेन कथं ज्ञानप्राप्तिः इत्यादिकं तु बहु विचारितमस्ति। अत्र तु तस्य कथनस्य अवकाशः नास्ति। यतः साक्षात् कर्मयोगः तावत् चित्तशुद्धिम् उत्पादयति, तद्वारा ज्ञानस्य साधनत्वेन प्रयोजकत्वेन वर्तते इत्यादिकं वेदान्तीनां सिद्धान्तः। एवमेव भक्तिमार्गेपि भक्तिमतां कर्माणि भक्तौ साधनरूपेण भवन्ति इति ज्ञायते। तर्हि तानि कर्माणि कीदृशानि भवेयुः? तर्हि भगवता कृष्णेन कर्मयोगः इति कर्मण्येवाधिकारस्ते मा फलेषु कदाचन एवं रूपेण कर्मयोगः उपदिष्टः। एवं यत्किमपि क्रियते चेदपि तत् भगवदर्पणेन यदि क्रियते तर्हि तत् कर्मयोगः इति तत्र। अतः कर्मयोगेन ज्ञानसिद्धिः अथवा भक्तिश्च भवति इति कारणात् कर्म तु साधनभूतमेव। परन्तु भक्तिज्ञानयोः मध्ये साध्यत्वमस्ति इति भाति। तथा च ज्ञानभक्त्योः समानता अस्ति वा अथवा किञ्चित् पौर्वापर्यम् अथवा उच्चावचत्वम् अस्ति वा इति विचारः यदि क्रियेत तर्हि भागवतरीत्या किं स्यात्? अत्रैव भागवते आरम्भे उच्यते योगास्त्रयो मया प्रोक्ताः नृणां श्रेयो विदित्सया ज्ञानं कर्म च भक्तिश्च नोपायोऽन्योऽस्ति कुत्रचित्। ज्ञानं कर्म च भक्तिश्च, तर्हि एते त्रयः विषयाः योगाः भवन्ति। ज्ञानयोगः, कर्मयोगः, भक्तियोगः। एतत् अतिरिच्य अन्यः कश्चन उपायो नास्ति इति सुस्पष्टं भागवते उक्तं। तत्र भक्तिविषये यदि पश्यामः, भक्तिः अतीव सुलभरूपेण विद्यमानः कश्चन उपायः इति ज्ञायते। अतः तात्विकरूपेण मया अत्र चरित्रादिकं तु सर्वैः ज्ञातम् इति कृत्वा चरित्रविषये प्रवेशः न क्रियते। तात्विकविषये यदि पश्यामः, भक्तिविषये भागवते अस्माभिः सम्पूर्णतया द्रष्टुं शक्यते। आरम्भात् अन्तिमपर्यन्तं भक्तिविषये अनेकेषां महतां वचनानि वर्तन्ते। अस्माभिः एवम् उच्यते, तत्र अम्बरीषचरित्रे भगवान् एव स्वयं वदति। दुर्वाससः समीपे स्वयं भगवान् कथयति, भोः अहं भक्तपराधीनः ह्यस्वतन्त्र इव द्विजा साधुभिः ग्रस्तहृदयः भक्तैः भक्तजनप्रियः। अहं भक्तपराधीनः, भक्तानाम् अहं पराधीनोऽस्मि। तर्हि भगवतः अपि पराधीनत्वं वर्तते। अस्माभिः उच्यते स्वतन्त्रः पुरुषः सः इति, परन्तु स्वयं भगवान् कथयति अहं पराधीनः। पराधीनत्वं कथं प्राप्तं भगवती इति प्रश्ने भक्तानां भक्त्या अहं वशीकृतोऽस्मि इति उच्यते भगवता। भक्तैः अहं वशीकृतः। कथं वशीकृतः? भक्त्या अहं वशीकृतः। वशीकुरु सत्स्त्रियः सत्पतिं यथा। सत्स्त्रियः नाम पातिव्रत्यादिधर्मयुक्ताः सत्यः स्त्रियः यथा स्वपतिं स्ववशे स्थापयन्ति, तद्वत् एते, यद्यपि इदं उपमानं वा भवतु अथवा दृष्टान्तो वा भवतु, अत्र स्त्रीणां स्वातन्त्र्यं नास्ति।
भर्तृपराधीनता तु वर्तते, परन्तु तत्तु व्यवहारे भाति। परं ताः स्त्रियः स्ववशे कुर्वन्ति भर्तारम्। तत्र कारणम् अस्ति प्रेम। अतः तादृशप्रेम्णा स्त्रियः यथा स्वकीयं पतिं स्ववशे कुर्वन्ति, परन्तु व्यवहारे तावत् भर्तृ अधीनाः भवन्ति स्त्रियः इत्येव भाति। तद्वत् भगवान् इति सर्वैः सह पूज्यो भवति। परं सः वदति अहं भक्तानाम् अधी अन्म्यूट् उमापति महोदय अन्म्यूट् कर्तव्यं, म्यूट् अभवत्। ओ अस्तु। तर्हि एतादृश भक्त्या भगवानेव परतन्त्रो जातः इति भक्तेः वैशिष्ट्यमस्ति। अहं किञ्चित् यतः पुराणे अनेकत्र अयं विषयः उक्तः अस्ति, परन्तु सयुक्तिकं सप्रमाणं किञ्चित् वक्तव्यमिति धिया तत्र भक्तिविषये उक्तान् श्लोकान् अत्र किञ्चित् वदामि। आरम्भे प्रथमस्कन्धे एव स्वनुष्ठितस्य धर्मस्य संसिद्धिः हरितोषणम्। यः कोऽपि धर्मः क्रियते स च धर्मः सुअनुष्ठितः यदि स्यात् तस्य फलं वर्तते संसिद्धिः हरितोषणम्। तर्हि भगवतः प्रीतिकरत्वेन यत् कर्म क्रियते तेन अस्माकं भक्तिः भवति इति अत्र भक्तेः साध्यत्वम् एवं कर्मणः साधनत्वं च उक्तं। तादृशभक्त्या किं भवति? शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधनोति सुहृत्सताम्। कर्मणः प्रयोजनं कर्मयोगस्य प्रयोजनम् उच्यते वेदान्तिभिः चित्तशुद्धिः इति। तादृशचित्तशुद्धिः अत्रापि भवति भक्त्यापि। अत्र भक्तेः इदमपि वैशिष्ट्यमस्ति, भक्तिः साध्यरूपापि वर्तते साधनरूपापि अस्ति। सामान्यतया अस्माभिः यदा दृश्यते तदानीं कर्मयोगः भक्तियोगः ज्ञानयोगः इति साधनत्वेन, परन्तु भागवते साध्यत्वेनापि भक्तिः उच्यते इति तद् अन्ते प्रतिपादयिष्यामि। अत्र साधनरूपेण विद्यमाना भक्तिः किं करोति? शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थः अभद्राणि विधुनोति सुहृत्सताम्। तर्हि सतां सुहृत् भगवान् स्वकथां शृण्वताम् अभद्राणि विधुनोति हृद्यन्तस्थः। अतः हृदये विद्यमानः भगवान् इति कारणात् हृदि विद्यमानमरणस्य नाम दोषमालिन्यस्यापि दूरीकरणम् एवं अन्यत् यद्यद्वर्तते तादृशं बाह्यमपि मालिन्यं सः विधुनोति। अतः चित्तस्य शुद्धिः जायते अनेनैव कारणेन इति तत्र उच्यते। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवती कुर्वन्ति आत्मप्रसादिनी। अतः एव कवयः भक्तिं परमया मुदा कुर्वन्ति, भगवती भक्तिं कुर्वन्ति। भक्तेः अत्र विशेषणं दत्तमस्ति आत्मप्रसादिनी। आत्मशब्दस्य अत्र मनः इत्यर्थः। तर्हि मनसः प्रसादः क्रियते, मनःशुद्धिः चित्तशुद्धिः यया भक्त्या क्रियते तादृशी भक्तिः सर्वैः साधुभिः स्वीक्रियते, भक्तिः क्रियते च। किञ्च भक्तेः किञ्चित् फलं भवति खलु। यत्किञ्चित् मनसि कृत्वा भक्तिः क्रियते लोके इति कृत्वा भक्त्या तावत् मोक्षः तु न प्राप्यते। भक्त्या तादृशभक्त्या तस्य सायुज्यम् अथवा सारूप्यम् इत्यादिकम् उपासनायां यस्य देवस्य अथवा यस्याः देवतायाः उपासना क्रियते तस्यां देवतायां विद्यमानानां श्रेष्ठ्यम् अथवा गुणाः आत्मनि भवन्तु धिया खलु क्रियते। उदाहरणार्थम् इदानीम् अग्नि उपासना यदि क्रियते तर्हि अग्निवत् तस्य तेजः भवेत्। एवं किञ्चित् सौन्दर्यादिकम् एवमेव धनप्राप्तिः इत्यादिकम् उच्यते। अतः भक्तिः यदि प्रदर्श्यते भगवती तत्र विद्यमानाः केचन गुणाः मयि भवन्तु इति धिया खलु क्रियते। अतः मोक्षसाधनत्वेन भक्तिः भवति वा, मोक्षः भवति वा भक्त्या
तर्हि ज्ञानेनैव भवति मोक्षः इति स्यात् इति प्रश्नस्य उत्तरं दीयते। भोः, तत्र तृतीयस्कन्धे द्वितीयस्कन्धे उच्यते अस्य कामस्य अथवा अस्याः कामनायाः कृते अस्याः देवतायाः उपासनं क्रियताम् इत्यादिकम् उक्त्वा अन्ते उच्यते अकामः सर्वकामो वा मोक्षकामः उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम्। तर्हि वैराग्यशीलः अकामः अथवा सर्वकामो वा इहलोके एतत् सर्वं भवतु इति यः कामयते अथवा परलोके मम इदं भवतु इति यस्य कामना अस्ति अथवा मोक्षकामः मुमुक्षुः यः वर्तते सोऽपि भक्तिं कुर्यात् तीव्रेण भक्तियोगेन यजेत पुरुषं परम्। तेन च ज्ञायते भक्तिः केवलम् अल्पसुखदात्री नास्ति परन्तु साक्षात् मोक्षप्रदायिनी वर्तते। एवं भक्त्याः अनेकं वैशिष्ट्यमस्ति। भक्तिः ज्ञानापेक्षया गरीयसी इत्यपि ज्ञायते। ध्रुवचरित्रे ध्रुवः तथा भगवन्तं स्तौति। तस्य स्तुतिपद्येषु ध्रुवेण एवम् उच्यते या निर्वृतिस्तनुभृतां तव पादपद्मध्यानात् भवज्जनकथा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथ मा भूत् किं त्वन्तकाशिलुलितात् पततां विमानात्। या निर्वृतिः तनुभृतां नाम शरीरिणां नराणां या निर्वृतिः यः परमानन्दः तव पादपद्मध्यानात् भवज्जनकथा श्रवणेन वा स्यात्। सन्तोषमहोदयैः आरम्भे एव उक्तं नवविधा भक्तिः वर्तते इत्यादि। तर्हि श्रवणं कीर्तनं विष्णोस्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं शिक्षमात्मनिवेदनम् इति या नवविधा भक्तिः प्रह्लादेन उक्ता। तत्र श्रवणभक्तिः अतीव सुलभा वर्तते, अतीव फलदायिनी अपि अस्ति। इदं तु भागवते एव अस्माभिः ज्ञातं, भागवतादेव ज्ञातुं शक्यते। आरम्भे एव भगवता व्यासेन एवम् उच्यते शुश्रूषिभिः तत्क्षणात्। भागवतं श्रोतव्यम् इति न, भागवते यदि शुश्रूषा भवति, श्रोतुम् इच्छा स्यात्, तावता एव तस्य चित्तशुद्धिः जायते इति सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषिभिः तत्क्षणात् इति द्वितीयश्लोके एव भगवता व्यासेन उक्तम् अस्ति। अतः तत्र भागवतश्रवणेच्छा मात्रेणैव चित्तशुद्धिः जायते। अतः श्रवणभक्तिः अतीव सुलभा वर्तते। एवं कीर्तनभक्तिः अपि अनेकत्र भागवते उच्यते एव। अतः अत्रापि तव पादपद्मध्यानात् भवज्जनकथाश्रवणेन वा स्यात्। भगवतः कथाश्रवणम् अथवा भक्तानां कथाश्रवणम् अनेन या निर्वृतिः जायते, इयं निर्वृतिः ब्रह्मानन्दतुल्या इति न, ततोपि अतिरिक्ता वर्तते, अतिशययुक्ता वर्तते। सा ब्रह्मणि स्वमहिमन्यपि नाथ मा भूत् इति ब्रह्मणि अपि स्वमहिमन्यपि। अतः आत्मानन्दे ब्रह्मण्यपि यः आनन्दः सः आनन्दः भगवतः कृष्णस्य अथवा भक्तानां श्रवणेन यः आनन्दः जायते तत्समानो नास्ति इति साक्षात् ध्रुवस्य कथनम्। एवमेव साक्षात् भगवता एव भक्तेः वैशिष्ट्यम् उच्यते। न साधयति मां योगः न सांख्यं धर्मबुद्धवा न स्वाध्यायः तपस्त्यागः नेष्टापूर्तं न दक्षिणा भक्त्याकम् एकया ग्राह्यः श्रद्धयात्मा प्रियः सतां भक्तिः पुनातिमन्निष्ठा शुपाकानपि संभवात्। साक्षात् भगवतः कृष्णस्यैव उद्धवं प्रति इयम् उक्तिः अस्ति। न साधयति मां योगः, योगेन अहं प्राप्तुं न शक्यः। न सांख्यं धर्मः, धर्मेणापि अहं न प्राप्तुं शक्यः। न स्वाध्यायस्तपस्त्यागः, यथा भक्तिः मम ऊर्जिता। यथा भक्त्या अहं ग्राह्यो अस्मि
तद्वत् अन्येन साधनेन न। अस्तु तर्हि ज्ञानेनापि भवति खलु इति सन्देहे अग्रे अग्रिमपदे एव वदति भक्त्याहम् एकया ग्राह्यः। ज्ञानापेक्षया भक्तिः विशिष्टा अस्ति इति ज्ञायते। भक्त्याहम् एकया अहं ग्राह्यः श्रद्धयात्मा प्रियः सताम्। अतः एव अत्रैव भगवता एव एकादशस्कन्धे उच्यते अस्मिन् लोके वर्तमानः सुधर्मस्थः अनघः शुचिः ज्ञानं विशुद्धिमाप्नोति मद्भक्तिं वा यदृच्छया। यः अस्मिन् लोके कर्मयोगम् अनुष्ठाति नाम सुधर्मस्थः अनघः शुचिः तर्हि दोषं विना स्वकीयं धर्मं करोति परन्तु तत्र फल इच्छापि नास्ति अतः शुचिः इति पदप्रयोगः कृतः। तर्हि फलतृष्णां विना फलेच्छां विना यः कर्म कुरुते सः ज्ञानं विशुद्धमाप्नोति। तर्हि कर्मयोगेन चित्तशुद्धिः तेन च ज्ञानप्राप्तिः इति ज्ञानं विशुद्धम् आप्नोति। एवं उक्त्वा भगवान् अग्रे वदति मद्भक्तिं वा यदृच्छया। मद्भक्तिं वा प्राप्नोति सः। तर्हि ज्ञानं वा प्राप्नोति मद्भक्तिं वा प्राप्नोति इति तौल्यमस्ति। ज्ञानम् अथवा भक्तिः इति वद् भाति परन्तु यदृच्छया इति पदं भक्तेः किञ्चित् वैशिष्ट्यम् आददाति। भागवतपुराणस्य अनेकाः व्याख्याः सन्ति। तत्र श्रीधरीयम् इति महद्भिः श्रीधरस्वामिभिः विरचिते भावार्थदीपिकाख्ये व्याख्याने यदृच्छाशब्दस्य अर्थः क्रियते यदृच्छयेति केवलज्ञानादपि भक्तेः दुर्लभतां द्योतयति। केवलज्ञानादपि भक्तेः दुर्लभतां द्योतयति यदृच्छा इति पदेन। तथा च कर्मयोगेन ज्ञानप्राप्तिः भवति परन्तु यदृच्छया कदाचित् दैवानुग्रहेण अथवा पुण्यविशेषेण कदाचित् भक्तिरपि स्यात्। अतः यथा कर्मयोगेन ज्ञानं तथा भक्तिः लभ्येत इति निश्चयेन वक्तुं न शक्यते। अतः भक्तिः दुर्लभा। अतः भागवते एवमपि एका सूक्तिः अस्ति मुक्तिं ददाति करिहिति स्म न भक्तियोगम्। तर्हि भगवान् मुक्तिमपि ददाति परन्तु भक्तियोगं न ददाति। तेन च भक्तिः मुक्तेः गरीयसी इति ज्ञायते। किञ्च ज्ञानभक्त्योः यद्यपि समानता दृश्यते परन्तु वैशिष्ट्यमस्ति ज्ञानापेक्षया भक्तेः इति कुत्रचित् तदपि ज्ञातुं शक्यते। तत्र साक्षात् ब्रह्मणः वाक्यमस्ति। साक्षात् ब्रह्मा वदति भगवन्तं दृष्ट्वा नाम इदं पद्यं दशमस्कन्धे अस्ति ब्रह्ममोहनलीलायां। सः ब्रह्मा वदति ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवतीयवार्तां स्थाने स्थिताः श्रुतिगतां तनुवाङ्मनोभिः ये प्रायसो अजितजितोऽप्यसितैस्त्रिलोक्याम्। तर्हि ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति। तर्हि ज्ञानार्थं प्रयासः मास्तु। ज्ञानप्राप्तिः अतीव दुर्लभा। तत्र साधनं तावत् अतीव कठिनमस्ति। अतः एव श्रीमद्भगवद्गीतायामपि भगवान् साङ्ख्ययोगः इति उक्त्वा तदपेक्षया कर्मयोगः इति द्वयोः मध्ये इदं भवतु इति वदति सः। यतः कर्मयोगः तु सुलभः इति भाति। यद्यत् क्रियते तत्सर्वं मदर्पणं कुरु इति वदति सः। साङ्ख्ययोगे किञ्चित् काठिन्यमस्ति इति द्वयोः मध्ये किञ्चित् उच्चावचत्वं प्रदर्शयति भगवान् नाम कर्तुः दृष्ट्या। तद्वत् अत्रापि ज्ञाने प्रयासम् उदपास्य ज्ञानार्थं प्रयासः यः क्रियते तदपेक्षया नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिताः श्रुतिगतां। यत्र कुत्रापि स्थित्वा स्वकीयस्थाने स्थित्वा श्रुतिगतां भवदीयवार्तां श्रुत्वा ये भवन्ति तैः त्वम् अजितजितः असि। तेषाम् अधीनः जातोऽसि त्वम् इति भगवन्तं सः स्तौति। एतादृशपद्यैः भागवते भक्तेः गरीयस्त्वं ज्ञानसमता अथवा ज्ञानापेक्षया गरीयस्त्वमपि ज्ञायते इति
स्थितिः अस्ति। अस्तु, तर्हि भागवतपुराणे भक्तेः एव स्थानम् उत्तममस्ति इति भाति, परन्तु ज्ञानस्यापि स्थानं ज्ञातव्यं। तत्र यदि विवेचनं कुर्मः तर्हि ज्ञानमेव अत्र उत्तमरूपेण, नाम ज्ञानप्राप्तिरेव साधीयसी वर्तते मनुष्यैः अथवा भक्तैः इति भागवतेन प्रदर्श्यते वा इति भाति। यतः इदं भागवतं पुराणं साक्षात् भगवता प्रथमं न ब्रह्मणे प्रोक्तमस्ति। आरम्भपद्ये एवम् उच्यते, आदिकवये इति, तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तर्हि आदिकवये तेने तद्भागवतं चतुश्लोकात्मकं भवति इति भागवते एव प्रोच्यते। तत्र किम् उच्यते, भक्तिविषये किमपि उच्यते वा भगवता नारायणेन उपदिष्टं वा इति यदि पश्यामः, नास्ति। तत्र तु केवलं ज्ञानं बोधितमस्ति। तत्र अहमेवासमेवाग्रे नान्यद्यत् सतसत्परं पश्चादहं यदेतच्च योपशिष्येत सोऽस्म्यहं हृदयर्थं यत् प्रदीयेत न प्रदीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टानि अप्रविष्टानि तथा तेष्व न तेष्वहम् एतावदेव जिज्ञासं तत्त्वजिज्ञासनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। एवं श्लोकचतुष्टयेन भगवता यत् उपदिष्टं तत्र ज्ञानमेव प्राधान्यम् अर्हति इति कृत्वा तस्यैव विवरणात्मकम् इदं पुराणं। तदेव भागवतं यत् भगवता नारायणेन ब्रह्मणे प्रोक्तं, तेन च नारदाय प्रोक्तं, तेन च नारदेन व्यासाय गीतं, तदेव व्यासेन शुकादिद्वारा लोके पुराणरूपेण प्रकाशितम् इति कृत्वा आधारभूतस्य श्लोकचतुष्टयात्मकस्य भागवतस्य मुख्यम् उद्देश्यं भवति ज्ञानमेव। अतः एव अस्मिन्नपि पुराणे यदि आरम्भे अन्ते च उपक्रमोपसंहारयोः यदि पश्यामः, तत्र ज्ञानविषयप्रतिपादकात्मकं पद्यं वर्तते। प्रथमं पद्यं भवति भागवतस्य साक्षात् व्यासेन प्रणीतम्। अग्रे या कथा भवति, सूत उवाच इति आरभ्य नैमिषेक्षेत्रे ऋषिशौनकादयः इति, तत्र तु कथा उच्यते, परन्तु श्लोकत्रयं यद्वर्तते आदौ तत्र साक्षात् व्यासेन स्वकीय अभिप्रायेण उक्तम् इति अस्माभिः स्वीक्रियते मङ्गलपद्यरूपेण। तत्र वेदान्तसूत्राणां प्रणेतृभिः व्यासाचार्यैः इदं पुराणं यदा लिखितुम् आरब्धं तदानीं तान्येव पदानि स्वीकृत्य आरम्भः कृतः इति उच्यते। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। अस्मिन् श्लोके विशेष्यपदमस्ति परं सत्यं धीमहि। सत्यस्वरूपं तं तत् परं ब्रह्म वयं ध्यायेम। तर्हि अत्र सा निर्दुष्टं सा किमपि नाम यत्किञ्चित् उपाधिरहितं ज्ञानम् अत्र उच्यते। अतः सर्वविध वेदान्तग्रन्थानां यः सारांशः भवति तत्प्रतिपादकः अयं श्लोकः। तथा च अत्र जन्माद्यस्य यतोऽन्वयात् इति यदा भगवतः सत्तानिरूपणार्थं जन्माद्यस्य यतः इति अस्माकं दृष्ट्या यद् जगत् दृश्यते, दृष्टिपथम् आयाति, तत्सर्वं यतः जातं, यतः प्रलीनं भवति, यस्मिन् अधिष्ठितं वर्तते तदेव ब्रह्म इति वेदान्ते यत् प्रोक्तं तदेव अत्र अन्वयव्यतिक जन्माद्यस्य यतोऽन्वयात् इतरतश्च इति
तेनैव रूपेण अत्र प्रतिपादितमस्ति। किञ्च तेजोवारिमृतां यथा विनिमयः यत्र त्रिसर्गः अमृषा इत्यादि पदैः वेदान्तविषयाः सम्यक् प्रतिपादिताः। तथा च पुराणस्यास्य आधारभूतः अपि वेदान्तविषयः, पुराणस्यास्य आरम्भः ग्रन्थः आरम्भश्लोकः अपि वेदान्तविषयप्रतिपादकः वर्तते। अन्तेपि एवमेव सः समापयति, तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। तच्छुद्धं विमलं विशोकम् अमृतं सत्यं परं धीमहि। एवमेव द्वादशस्कन्धस्य 13 अध्याये नाम अन्तिमाध्याये सत्यं परं धीमहि इति भगवतः व्यासस्य वचनं। तेन अयं ग्रन्थः अथवा इदं पुराणं ज्ञानविषये एव बोधयति अस्मान् इति सम्यक् ज्ञायते। एवमेव अत्र यद्यपि स्वीकृतः विषयः पुराणविषयः, परन्तु अहम् आलङ्कारिकः इति धिया सः तादृश अलङ्कारसंस्कारः तु वर्तते एव। अतः सोऽपि विषयः बुद्धोत्थितः तदा जायते। तत्र अर्थशक्तिमूलध्वनौ एवं त्रैविध्यम् उच्यते। स्वतःसम्भवी कविप्रौढोक्तिः कविनिबद्धप्रौढोक्तिः इति। तद्वत् अत्रापि भक्तिविषये यद्यद् उच्यते तत्सर्वं कविनिबद्धभक्तिप्रौढोक्तिरूपेण दृश्यते। अत्र यानि पात्राणि सन्ति, ध्रुवः वा प्रह्लादो वा अथवा ब्रह्मा वा इत्यादि कविनिबद्धवक्तारः इतिवत् अत्रापि कानिचन पात्राणि यानि सन्ति तन्मुखात् भक्तेः गरीयस्त्वं किं बहुना भगवतः एव वचनेन वा भवतु तत्तु व्यासस्य वचनम् इति अस्माभिः नाङ्गीक्रियते। भगवता यदुक्तं तत्तु व्यासेन लिखितमस्ति। तर्हि उद्धवः एवं वदति, भगवान् एवम् उक्तवान्, तर्हि भगवद्वचनम् इति। परन्तु ग्रन्थकर्तारः ये वर्तन्ते व्यासमहर्षयः, तेषां वचने तावत् ज्ञानस्यैव प्राधान्यमस्ति इति कविप्रौढोक्तिरूपेण अत्र यदि पश्यामः तर्हि अत्र जन्माद्यस्येतः इति पद्ये एवम् अन्ते च सत्यं परं धीमहि इति ज्ञानविषयरूपे एव प्राधान्यं वर्तते अस्मिन् भागवतपुराणे इति ज्ञातुं शक्यते। तत्र तस्य इतोपि किञ्चित् वैशिष्ट्यं वक्तव्यं चेत् साक्षात् ध्रुवः अपि यः भक्तेः गरीयस्त्वम् उक्तवान् सोऽपि ध्रुवः ज्ञानविषयकानि पद्यानि उक्तवान्। तत्र तस्य स्तुतौ एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाक्षयोरुगुणया महदाद्यशेषं सृष्ट्वा अनुविश्य पुरुषः तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि। एकस्त्वमेव, त्वम् एक एव, तर्हि सर्वं खल्विदं ब्रह्म अथवा सर्वं तद्विना किमपि नास्ति इत्यादिकं यद् उच्यते वेदान्तिभिः अद्वैतम् इति, तर्हि द्वितीयं किमपि नास्ति इति यथा शास्त्रसिद्धान्तः, तर्हि तत् एकं किं तद् भगवान् एव, परं ब्रह्मम् एव, ब्रह्म एव सर्वकारणभूतं सर्वात्मकं च जगत् तदेव इति वेदान्तिनां कथनमस्ति। तद्वदेव अत्र ध्रुवः एकस्त्वमेव भगवन्, त्वम् एक एव, परन्तु दृश्यते खलु नाना वस्तूनि दृश्यन्ते खलु लोके, सत्यम् इदं सर्वं त्वन्मायया निर्मितं। तर्हि एकस्त्वं भगवन् इदम् आत्मशक्त्या मायाक्षया उरुगुणया महदादि अशेषं, महत्तत्त्वं अहङ्कारः एवं पञ्चभूतानि एवं तन्मात्राणि सर्वं, तर्हि इन्द्रियादीनि सर्वाणि मायया विरचय्य अनन्तरं तानि सर्वाणि अपि जडानि भवन्ति खलु, अतः सृष्ट्वा अनुविश्य पुरुषः तदसद्गुणेषु असत्स्वरूपेषु तेषु स्वयं भगवतः चैतन्यस्य प्रवेशेन सर्वं भाति, नानेव भाति। तर्हि नानावस्तूनि दृश्यन्ते, यानि दृश्यन्ते तानि सर्वाणि एकमेव। किम् एकं तत्? त्वमेव। तत्र दृष्टान्तः उच्यते दारुषु विभावसु वद्विभासि। मैच बॉक्स अस्ति,
तर्हि तत्र यदि अनेकानि काष्ठानि भवन्ति ततः यदि दीपप्रज्वालनं क्रियते नाम तत्र तस्य दाहकत्वम् उत्पाद्यते तदानीं नानारूपेण दीपावलिसमये भिन्नभिन्न नाम कृष्णवर्णेन हरितवर्णेन रक्तवर्णेन नाना विभाति वसु नाम नाना विभाति खलु अग्निः। एवमेव काष्ठः यदि अल्पः भवेत् काष्ठं यदि अल्पं स्यात् तर्हि अल्परूपेण अग्निः, यदि महत् काष्ठं स्यात् तर्हि महान् अग्निः दृश्यते। तर्हि अग्निः तु एक एव, परन्तु यथा अग्नेः भेदः लोके स्वीक्रियते प्रत्यक्षरूपेण अनुभूयते तद्वत् एकः त्वमेव नानाभासी। अमुं विषयं प्रह्लादोऽपि वदति एकस्त्वमेव जगते दमुष्ययत्वम् आद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैः अवस्थितः तदनुप्रविष्टः। एवम् अनेकैः अयं विषयः। अतः जगत् ब्रह्म अभिन्नम्, यतः ब्रह्मैव सत्यं वर्तते तद् अभिन्नं वर्तते जगत्, अतः दृश्यमानं सर्वं मृषैव। तत् कीदृशरूपेण मिथ्या इत्यादिकं तु वेदान्तिभिः तत्र वेदान्तशास्त्रे बहुधा विचारितमस्ति। परम् इदमेव सत्यं, किं सत्यं ब्रह्मैव सत्यम् इति तु तेषां सिद्धान्तः सर्वैः अङ्गीकृतः। अयमेव विषयः भागवतपुराणस्यापि वर्तते इति ज्ञायते। अतः भागवते ज्ञानस्य वैशिष्ट्यमस्ति, ज्ञानस्यैव प्राधान्यं वर्तते। एवमेव श्रुतिगीता इति साक्षात् वेदेनैव उच्यते। कुतः वेदेन उच्यते इति मया आरभ्यते इति चेत् इदं पुराणरत्नं वेदान्तरूपेणैव स्वीकृतमस्ति वर्तते इति साक्षात् भगवता व्यासेन उच्यते। निगमकल्पतरोः गलितं फलं शुकमुखात्। तर्हि निगमकल्पतरोः फलमिदं वेदरूपस्य वृक्षस्य फलरूपेण विद्यमानम् इदं पुराणम् इति कथनेन वेदान्तः एव अत्र विषयः भवति। अतः ज्ञानस्यैव अत्र प्राधान्यं वर्तते इति ज्ञायते। तर्हि तादृशज्ञानस्य सम्पादनार्थं किं कर्तव्यं? तत्र पृथुमहाराजानं दृष्ट्वा सनत्कुमारः वदति चतुर्थे स्कन्धे शास्त्रेषु इयानेव सुनिश्चितो नृणां क्षेमस्य सद्ध्यग्विमृशेषु हेतुः। सर्वेषु शास्त्रेषु सद्ध्यग्विमृशेषु सम्यक् विचारयोग्येषु शास्त्रेषु इयानेव हेतुः सुनिश्चितः। अयमेव हेतुः। कः हेतुः? असङ्गः आत्मव्यतिरिक्ते आत्मनि दृढारतिः ब्रह्मणि निर्गुणे च या। असङ्गः आत्मव्यतिरिक्ते नाम अनात्मनि, आत्मभिन्ने सर्वस्मिन् अपि वस्तुनि अनासक्तिः नाम असङ्गः, तत्र विरागत्वं। तर्हि आत्मव्यतिरिक्ते अनात्मनि असङ्गः तावता न, आत्मनि दृढारतिः ब्रह्मणि निर्गुणे च या। आत्मनि दृढारतिः कर्तव्या। आत्मनि दृढारतिः नाम कीदृशः आत्मा अयम्? अतः ब्रह्मणि, ब्रह्मपदवाच्यः यः आत्मा वर्तते निर्गुणे। तर्हि निर्गुणः निराकारः यः आत्मा वर्तते तत्र दृढारतिः कर्तव्या। तर्हि मुमुक्षुत्वम् इति अर्थात् आभाति। अयमेव विषयः शास्त्रेषु इयानेव अनात्मविषये असङ्गः आत्मनि दृढारतिः। अयमेव सर्वशास्त्रसङ्ग्रहविषयः इति साक्षात् सनत्कुमारेण उच्यते। एवं वेदान्त आरम्भात् अन्तिमपर्यन्तं वेदान्तविषयाः एव उच्यन्ते अत्र भागवते। किं बहुना अन्ते भगवता एव उच्यते सर्ववेदान्तसारं हि श्रीभागवतमिष्यते। तर्हि सर्ववेदान्तसारं हि श्रीभागवतं, तर्हि वेदान्तस्य विषयः वर्तते ज्ञानमेव। तथा च भागवते ज्ञानस्यैव भक्त्यपेक्षया किञ्चित् वरीयस्त्वं च भवति इति भाति।
तत्र वेदान्ते अनेके विषयाः विचारिताः। तादृश अनेके विषयाः अत्रापि भागवते तत्र विचारिताः भवन्ति। यद्यपि बन्धमोक्षयोः विषये महान् विचारः कृतः अस्ति वेदान्ते, वेदान्तदर्शने, तर्हि तादृशविचारस्य फलरूपेणैव कैवल्यादेव नाम ज्ञानादेव तु कैवल्यम् इत्यादि। तर्हि ज्ञानेन मोक्षः, बन्धस्य निवृत्तिः, अज्ञानेन यः बन्धः जातः तस्य निवृत्तिः जायते ज्ञानेन इति भाति, तथा तैः उच्यते। तर्हि ज्ञानप्राप्त्यर्थं किं कर्तव्यम् इत्यादि विचारः, तदर्थमेव श्रोतव्यः, मन्तव्यः, निधिध्यासितव्यः इत्यादि वाक्यजन्य ज्ञानप्राप्तिः अपेक्षते इत्यादि। एते विषयाः यद्यपि तत्र विचारिताः, अन्ते वेदान्तशास्त्रे एव एतादृशबन्धमोक्षादिकं वास्तविकं न इति प्रतिपादितम्। यद्यपि बन्धः, जीवस्य बन्धः इति उच्यते, अनन्तरम् एतादृश वेदान्तश्रवणेन मोक्षः इति उच्यते, परन्तु इदं द्वयमपि वास्तविकं न। तद् अयमपि विषयः अत्र भगवता उच्यते, साक्षात् कृष्णेनैव। बद्धो मुक्त इति व्याख्या गुणतो मे न वस्तुतः, गुणस्य माया मूलत्वात् न मे बन्धो न मोक्षणम्। बद्धो मुक्त इति व्याख्या गुणतः। गुणः नाम अत्र मायायाः त्रिगुणः, सत्त्वं रजः तमः इति। तर्हि गुणतः मे बन्धः, बद्धः, मुक्तः इति व्यवहारो वर्तते, वस्तुतः न। गुणस्य मायामूलत्वात्, तर्हि मायामूलकः भवति गुणः, तेनैव कारणेन आत्मनः बन्ध इति मोक्ष इति च व्यवहारः वस्तुगत्या न मे बन्धो न मोक्षणम्। आत्मा बद्धः वर्तते, इदानीं मुक्तः अस्ति, मुक्तः, मुक्तात्मा, जीवन्मुक्तः इत्यादि व्यवहारः तावत् वस्तुगत्या सत्यं न, वास्तविकं न। अतः एव दशमस्कन्धे भगवता ब्रह्मणापि उच्यते, नाम तस्य स्तुतौ साक्षात् भगवन्तं दृष्ट्वा वदति सः, अज्ञानसंज्ञो भवबन्धमोक्षौ द्वौ नाम नान्यौस्तहृदयज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाने तरणा विवाहणी। अजस्रनित्यात्मनि केवले परे विचार्यमाने। यदि वास्तविकं ब्रह्म विचार्यते चेत् तदानीम् इदं सर्वं मिथ्या इति ज्ञायते। नाम अज्ञानसंज्ञो भवबन्धमोक्षौ, भवबन्धः संसारबन्धः इति यत् संज्ञा उच्यते, संज्ञा भवति, एवं मोक्षः इति इदं द्वयमपि अज्ञानसंज्ञौ, अज्ञानेन कृतौ। अतः अज्ञानसंज्ञो भवबन्धमोक्षौ, यतः द्वौ नाम नान्यौ स्तः हृदयज्ञभावात्। सत्यात् ब्रह्मणः किञ्चित् अन्यत् किमपि नास्ति खलु, अतः द्वौ नाम नान्यौ स्तः, अन्यौ द्वौ नास्त्येव। अतः बन्धः मोक्षः इत्यादिकं वास्तविकं न। अतः एव तेनैव उच्यते, एते तरन्तीव भवानृतां बुद्धिम्। एतादृश ज्ञानप्राप्त्यर्थं वेदान्ते अनेके मार्गाः उक्ताः। तर्हि तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत्, समित्पानि श्रोत्रियं ब्रह्मनिष्ठम् इति गुरुमुखेन वेदान्तश्रवणादिकं कृत्वा ज्ञानं प्राप्तव्यम्। तदेव अत्रापि उच्यते, ब्रह्मणा गुरुवर्गलब्धोपनिषत्सु चक्षुषा। तर्हि गुरुरूपः यः सूर्यः अस्ति, तद्वारा यत् नेत्रं प्राप्तं गुरुवर्गलब्ध उपनिषत्सु चक्षुषा, तेन नेत्रेण बन्धः गच्छति इति वास्तविकं न। अतः एते तरन्तीव भव अनृतां बुद्धिं, तरन्ति इव। वस्तुतः तत्र तरणं नास्ति, संसारसागरः इत्यादिकम् उच्यते, परन्तु तत् सर्वं वास्तविकं न। भव अनृतां बुद्धिं, संसाररूप अनृतां बुद्धिः, मिथ्यारूपः असत्यरूपः अयम् अर्णवः, तस्य तरणं तावत् यः मिथ्याभूतः वर्तते अर्णवः,
स एव स्वयं मिथ्या तर्हि तस्य तरणं भवति वा? अतः तरन्ती इव एवं प्रयोगः क्रियते। तर्हि वेदान्तविषयगर्भितं वर्तते इदं रत्नम् इति ज्ञायते। अतः भागवते वेदान्तस्य स्थानमेव अतीव महत्त्वं प्राप्नोति इति भाति। अतः इदं पुराणं पारमहंस्यम् इति उच्यते। परमहंससंहिता इति श्रीमद्भागवते पारमहंस्यां संहितायाम् इति प्रति अध्यायं परमहंसानां कृते विद्यमाना संहिता इति उच्यते। श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियम् इति। तर्हि पारमहंस्यं परमहंसानां कृते सन्यासिनां कृते योग्यं पुराणम् इति उच्यते इति कारणात् ज्ञानस्य प्राधान्यं भवति इति भाति। तथा च भक्तेः अपि गरीयस्त्वं येन पुराणेन प्रकाशितं तेनैव पुराणेन ज्ञानस्यापि गरीयस्त्वं प्रकाशितम् इति तु सत्यमेव। तेन च इदानीम् अस्माकं जिज्ञासा तु अवश्यं स्यात्। उभयोः यद्यपि प्राधान्यं भवद्भिः प्रदर्श्यते, द्वयोः मध्ये कर्मणः तु जायस्त्वं नास्ति इति पूर्वमेव उक्तमस्ति। भक्तिज्ञानयोः समत्वं यदि स्वीक्रियते वा, अथवा भक्तिरपेक्षया ज्ञानं किञ्चित् विशिष्टम् अथवा ज्ञानापेक्षया भक्तिः किञ्चित् विशिष्टा इति स्वीक्रियते वा, नाम भागवतरीत्या इति जिज्ञासायां वस्तुगत्या ज्ञानयुक्तभक्तिः अपेक्षिता। महोदय स्थगितम्। उमापतिवर्य भक्तेः किञ्चित् वैशिष्ट्यं अन्म्यूट् कुर्वन्तु। उमापतिवर्याः अन्म्यूट्। क्षम्यतां मध्ये स्थगनं जातम्। तथा च ब्रह्मेति परमात्मेति भगवान् इति शब्दते। तत् श्रद्धानाः मुनयः ज्ञानविज्ञानयुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया। तर्हि भक्तेः एव गरीयस्त्वं भक्त्या श्रुतगृहीतया। कीदृशभक्त्या? ज्ञानवैराग्ययुक्तया भक्त्या इति चात्मानम् आत्मनि च आत्मानं पश्यन्ति इति प्रथमस्कन्धे ज्ञानवैराग्ययुक्तया भक्त्या। तथा च ज्ञानस्य गरीयस्त्वं प्राधान्यं तु वर्तते, भक्तेः अपि प्राधान्यं दृश्यते, परम् अत्र ज्ञानयुक्ता भक्तिः उच्यते। तेन समत्वं भाति। तथा च अत्र विद्यमाना भक्तिः तु साध्यरूपा, साधनरूपा न। साध्यरूपा इति कुतः उच्यते? ज्ञानप्राप्तेः अनन्तरं भक्तिः अपेक्षते इति वैष्णवसम्प्रदाये स्थितिः। नाम ज्ञानेन तु मोक्षः तु भवत्येव। तर्हि ज्ञानं किं? ज्ञानेन मोक्षः इति मोक्षशब्दस्य पुनः स्थगितं भवति। ब्रह्मानन्दानुभवे अपि क्षम्यतां मध्ये मध्ये किञ्चित् स्थगनं जायते।
तर्हि तत्र भक्तेः द्वैविध्यं पराभक्तिः अपराभक्तिः इति उच्यते। तथा च पराभक्तिः इति या उत्तमा भक्तिः साध्यरूपा भवति सा एव गोपिकादीनां वर्तते इति नारदेन उच्यते। सा तस्मिन् परमप्रेमरूपा इति भक्तेः लक्षणम् उच्यते तैः। परमप्रेमरूपा या वर्तते सा एव भक्तिः इत्यभिगीयते। तादृशभक्तेः उदाहरणरूपेण यथा व्रजगोपिकाणाम् इति उच्यते। तर्हि व्रजे विद्यमानाः गोप्यः कीदृश्यः आसन्? तर्हि तासां या भक्तिः अस्ति सा तु साधनभक्तिः नास्ति, किञ्चित् तेन किञ्चित् साध्यते इति न। अतः तादृश्यः गोप्यः भक्तिमत्यः आसन्। तासां तर्हि ज्ञानम् आसीद्वा? अवश्यम् आसीत्। यदि ज्ञानं नास्ति, भगवान् अयं कृष्णः अस्मत् समानः इति यदि चिन्ता स्यात् तर्हि रासक्रीडायां तासां भीतिरेव उत्पन्ना स्यात्। अङ्गनामन्तरे माधवः माधवं, तर्हि युगपत् अनेकेषां कृष्णानां यदा दर्शनं जायते भीताः भवेयुः। परन्तु गोप्यः तथा न आसन्। तासां तादृशी बुद्धिः आसीत्, तासां तथा अयं भगवान् एव इति बुद्धिः आसीत्। अतः तत्र रासवर्णना आरम्भे अपि जगुः गुणमयं देहम् इति शुकेन वर्ण्यते। तर्हि इदं गुणमयं यद् देहः, अयं गुणमयः यः देहः, तादृशं देहं परित्यज्यैव ताः रासं प्रति गतवत्यः। तर्हि तासामपि वाक्यं तथा वर्तते, अयं भगवान् एव। अतः अयं साक्षात् भगवान् एव ब्रह्मणः प्रार्थनया वा अथवा भूम्याः भार अपनोदनार्थं वा साक्षात् भूमौ आगतवान् अस्ति इति तथा व्रजभुवात् तर्हि तथा तैः विखनसार्थितः विश्वगुप्तये। तर्हि विखनसा अर्थितः अयं विश्वगुप्तये आगतः इति तादृशज्ञानमस्ति। अयं भगवान् इति ज्ञात्वा तेन साकं भक्तिमस्थित्वा रासं कृत्वा भक्तिं कुर्वत्यः आसन् इति ज्ञानभक्त्योः समुच्चयः वर्तते। अतः अत्रापि ज्ञानवैराग्ययुक्तया भक्त्या पश्यन्ति इति श्लोकेन किञ्च श्रेयश्रुतिं भक्तिमुदस्यते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसो क्लेशलये वसिष्यते नान्यत् यथा स्थूलतुषावघातिनाम्। श्रेयश्रुतिं भक्तिमुदस्य, ब्रह्मणः इदं वाक्यं। श्रेयश्रुतिं भक्ति, श्रेयसः परमसाधनभूतां भक्तिं त्यक्त्वा यदि केवलबोधलब्धये क्लिश्यन्ति, केवलज्ञानार्थं ये क्लेशम् अनुभवन्ति तेषां क्लेशलः एव शिष्यते, नान्यत् न, अन्यत् न। तर्हि क्लेशः एव शिष्यते। तत्र उदाह्रियते स्थूलतुषावघातीनां। स्थूलतुषावघातीनां किञ्चित् अन्नं तु न प्राप्यते, तण्डुलं तु न प्राप्यते एव, तद्वत् अत्रापि व्यर्थः प्रयासः इति कथनेन वैशिष्ट्यमस्ति। अतः भक्तिं त्यक्त्वा ज्ञानप्राप्तिः तु न रोचते भागवते। अतः भक्त्या साकं विद्यमानं ज्ञानमेव अत्र भागवते सर्वत्र कथासु अस्माभिः चरित्रेषु अपि द्रष्टुं शक्यते। यदा मया पूर्वमेव उक्तं कविप्रढोक्तिः कविनिबद्धप्रढोक्तिः तद्वत् सुरसम्भवी इति यदि पश्यामः, भागवते विद्यमानाः सर्वे भक्ताः भक्तेः वैशिष्ट्यमपि वदन्ति, ज्ञानस्यापि वैशिष्ट्यं वदन्ति, परन्तु ते स्वयं कथं वर्तन्ते, भक्तिज्ञानयुक्ताः भवन्ति। तथा च सर्वैः अपि आरम्भे किञ्चित् ज्ञानेन आरभ्यते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति इति भगवानेव अन्तर्यामी भूत्वा मां प्रचोदयति इति आरभ्य ध्रुवः अन्ते भक्तिमुहुः प्रवहतां त्वयि मे प्रसङ्गः इति सत्सङ्गतिं प्रार्थयते। तथा च सर्वेषामपि नमस्ये पुरुषं त्वाद्यम् इति कुन्तिः प्रस्तौति, परन्तु कृष्णाय वासुदेवाय इति भक्तिं प्रदर्शयति। साक्षात् स्वयं देवकी अपि रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिष निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् एवं भगवान् अयं साक्षात् परमपुरुषः इति उक्त्वा स्तोत्रं कृत्वा, भो इदं यद्रूपम् अस्ति चतुर्भुजम्, इदं तु किञ्चित्
आच्छादय यतः अयं कंसः मातुलः महान् दुष्टः इति भक्त्या एव एवं वक्तुं शक्नोति सः। अतः यानि पात्राणि अत्र भागवते प्रदर्शितानि सन्ति तेषां दृष्ट्या यदि पश्यामः तर्हि ज्ञानभक्त्योः समुच्चयः वर्तते। ज्ञानं विना केवलज्ञानम् अत्र नास्ति, केवलभक्तिरपि न दृश्यते। याः अथवा ये भक्ताः वर्तन्ते तेषां ज्ञानमपि वर्तते इति वैशिष्ट्यम्। अतः एव अन्ते स्वयं व्यासेनापि उच्यते भागवतस्य अन्तिमस्कन्धे त्रयोदशाध्याये नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनम्। अतः अच्युतभाववर्जितं नैष्कर्म्यमपि ज्ञानं न शोभते इति एतादृशकथनेन भक्तिसहितं ज्ञानम्। अतः भक्तेः वैशिष्ट्यमस्ति वा अथवा ज्ञानस्य किञ्चित् गरिमा वर्तते वा इति प्रश्ने उभयोः मिलित्वा अत्र भागवते प्रदर्शनं कृतं भगवता व्यासेन इति। अत्र अयं तु न निश्चितः विषयः, मदीयबुद्ध्या यद् आलोचितं तदनुगुणेन अत्र किञ्चित् प्रस्तुतं वर्तते। अतः एतादृशरीत्या श्रीमद्भागवतपुराणे ज्ञानभक्त्योः किञ्चित् स्थानमस्ति इति उक्त्वा अवकाशं दत्तवद्भ्यः एवम् अत्र साक्षात् उपविश्य श्रुतवद्भ्यश्च सर्वेभ्यः महद्भ्यः ज्येष्ठेभ्यश्च मम कार्तज्ञं निवेद्य समापयामि। धन्यवादः, नमस्कारः। धन्यवादाः। तत्र भागवतोत्तमैः भवादृशैः उच्यते अहो भाग्यम् इति अन्तगोपव्रजौ कथां तथा